श्रीगणेशाय नमः। श्रीसूर्याय नमः। अथ श्री आदित्यहृदयस्तोत्रम्। ॐ ततो युद्धपरिश्रान्तं समरे चिन्तया स्थितं रावणं चाग्रतो दृष्ट्वा युद्धाय समुपस्थितं दैवतैश्च समागम्य दृष्टुमभ्यागतो रणम् उपगम्याब्रवीद्राम मगस्त्यो भगवान् ऋषिः। राम राम महाबाहो शृणुगुह्यं सनातनं येन सर्वा नरीन् वत्स समरे विजयिष्यसि। आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनं जयावहं जपं नित्यं अक्षयं परमं शिवं सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनं चिन्ताशोकप्रशमनम् आयुर्वर्धनमुत्तमं रश्मिमन्तं समुद्यन्तं देवासुरनमस्कृतं पूजयस्व विवस्वन्तं भास्करं भुवनेश्वरं सर्वदेवात्मको येष तेजस्वी रश्मिभावनः एष देवासुरगणान् लोकान् पाति गभस्तिभिः। एष ब्रह्मा च विष्णुश्च शिवः स्कन्दः प्रजापतिः महेन्द्रो धनदः कालो यमः सोमो अपां पतिः पितरो वसवः साध्या अश्विनौ मरुतो मनुः वायुर्वह्निः प्रजाप्राणो ऋतुकर्ता प्रभाकरः आदित्यः सविता सूर्यः खगः पूषा गभस्तिमान् सुवर्णसदृशो भानुर्हिरण्यरेता दिवाकरः हरिदस्वः सहस्रार्चिः सप्तसप्तिर्मरीचिमान् तिमिरोन्मथनः शम्भुस्त्वष्टा मार्तण्डकोऽंशुमान् हिरण्यगर्भः शिशिरस्तपनो भास्करो रविः अग्निगर्भोदितेः पुत्रः शङ्खः शिशिरनाशनः व्योमनाथस्तमो भेदी ऋग्जजुःषामपारगः घनवृष्टिरपां मित्रो विन्ध्यवीथिप्लवङ्गमः आतपीमण्डली मृत्युः पिङ्गलः सर्वतापनः कविर्विश्वो महातेजाः रक्तः सर्वभवोद्भवः नक्षत्रग्रहताराणाम् अधिपो विश्वभावनः तेजसामपि तेजस्वी द्वादशात्मन्नमोऽस्तु ते। नमः पूर्वाय गिरये पश्चिमायाद्रये नमः ज्योतिर्गणानां पतये दिनाधिपतये नमः जयाय जयभद्राय हर्यस्वाय नमो नमः। नमो नमः सहस्रांशो आदित्याय नमो नमः। नम उग्राय वीराय सारंगाय नमो नमः। नमः पद्मप्रबोधाय मार्ताण्डाय नमो नमः। ब्रह्मेशानाच्युतेशाय सूर्यायादित्यवर्चसे भास्वते सर्वभक्ष्याय रौद्राय वपुषे नमः। तमोघ्नाय हिमघ्नाय शत्रुघ्नायामितात्मने कृतघ्नघ्नाय देवाय ज्योतिषां पतये नमः। तप्तचामीकराभाय वह्नये विश्वकर्मणे नमस्तमोभिनिघ्नाय रुचये लोकसाक्षिणे नाशयत्येष वैभूतं तदेव सृजति प्रभुः पायत्येष तपत्येष वर्षत्येष गभस्तिभिः एष सुप्तेषु जागर्ति भूतेषु परिनिष्ठितः एष एवाग्निहोत्रं च फलं चैवाग्निहोत्रिणां वेदाश्च कृतवश्चैव क्रतूनां फलमेव च यानि कृत्यानि लोकेषु सर्व एषु रविः प्रभुः एनमापत्सु कृच्छेषु कान्तारेषु भयेषु च कीर्तयन् पुरुषः कश्चिन् नावशीतति राघव पूजयस्वेनमेकाग्रो देवदेवं जगत्पतिम् एतत् त्रिगुणितं जप्त्वा युद्धेषु विजयस्यसि
अस्मिन् क्षणे महाबाहो रावणं त्वं वधिष्यसि। एवमुक्त्वा तदागस्त्यो जगाम च यथागतम्। एतत् श्रुत्वा महातेजा नष्टशोको भवत्तदा। धारयामास सुप्रीतो राघवः प्रियतात्मवान्। आदित्यं प्रेक्ष्य जप्त्वा तु परमहर्षमवाप्तवान्। त्रिराचम्य शुचिर्भूत्वा धनुरादाय वीर्यवान्। रावणं प्रेक्ष्य हृष्टात्मा युद्धाय समुपस्थितं। सर्वयत्नेन महता वधे तस्य धृतोऽभवत्। अथ रविर्वदन्निरीक्ष्य रामं मुदितमनाः परमं प्रहस्यमाणः। निशिचरपतिसंशयं विदित्वा सुरगणमध्यगतो वचस्त्वरेति। ॐ श्री सूर्यनारायणाय नमः। अथ सूर्यस्तोत्रं विनियोगः। अस्य श्री भगवदादित्यस्तोत्रमहामन्त्रस्य अगस्त्य भगवान् ऋषिः अनुष्टुप् छन्दः। श्री सूर्यनारायणो देवता। ह्रां बीजं ह्रीं शक्तिः ह्रूं कीलकं। श्री सूर्यनारायण देवता प्रसाद सिद्ध्यर्थे पाठे विनियोगः। अथ ध्यानम्। ध्याये सूर्यमनन्तशक्तिकिरणं तेजोमयं भास्वरं। भक्तानामभयप्रदं दिनकरं ज्योतिर्मयं शङ्करम्। आदित्यं जगदीशमच्युतमजं त्रैलोक्यचूडामणिं। भक्ताभीष्टवरप्रदं दिनमणिं मार्तण्डमाद्यं शुभम्। अथ स्तोत्रम्। ब्रह्मा विष्णुश्च रुद्रश्च ईश्वरश्च सदाशिवः पञ्चब्रह्ममयाकाराः येन जाता नमामि तं। कालात्मा सर्वभूतात्मा वेदात्मा विश्वतोमुखः। जन्ममृत्युजराव्याधि संसारभयनाशनः। ब्रह्मस्वरूप उदये मध्याह्ने तु सदाशिवः। अस्तकाले स्वयं विष्णुः त्रयीमूर्तिदिवाकरः। एकचक्रो रथो यस्य दिव्यः कनकभूषितः। सोऽयं भवतु नः प्रीतः पद्महस्तो दिवाकरः। पद्महस्तः परञ्ज्योतिः परेशाय नमो नमः। अण्डयोने कर्मसाक्षिन् आदित्याय नमो नमः। कमलासनदेवेश कर्मसाक्षिन्नमो नमः। धर्ममूर्ते दयामूर्ते तत्त्वमूर्ते नमो नमः। सकलेशाय सूर्याय सर्वज्ञाय नमो नमः। क्षयापस्मारगुल्मादि व्याधिहन्त्रे नमो नमः। सर्वज्वरहरं चैव सर्वरोगनिवारणं स्तोत्रमेतत् शिवप्रोक्तं सर्वसिद्धकरं परं। सर्वसम्पत्करं चैव सर्वाभीष्टप्रदायकं। सर्वसम्पत्करं चैव सर्वभीष्टप्रदायकम्। ॐ श्री सूर्यनारायणाय नमः इति श्री सूर्यस्तोत्रम् श्री सूर्यार्पणमस्तु। अथ श्री आदित्यहृदयस्तोत्रम्। ॐ ततो युद्धपरिश्रान्तं समरे चिन्तया स्थितं रावणं चाग्रतो दृष्ट्वा युद्धाय समुपस्थितं। दैवतैश्च समागम्य द्रष्टुमभ्यागतो रणम् उपगम्याब्रवीद्राम मगस्त्यो भगवान् ऋषिः। राम राम महाबाहो शृणुगुह्यं सनातनं येन सर्वा नरीन् वत्स समरे विजयस्यसि।
आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनं जयावहं जपं नित्यं अक्षयं परमं शिवं सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनं चिन्ताशोकप्रशमनम् आयुर्वर्धनमुत्तमं रश्मिमन्तं समुद्यन्तं देवासुरनमस्कृतं पूजयस्व विवस्वन्तं भास्करं भुवनेश्वरं सर्वदेवात्मको येष तेजस्वी रश्मिभावनः एष देवासुरगणान् लोकान् पाति गभस्तिभिः एष ब्रह्मा च विष्णुश्च शिवः स्कन्दः प्रजापतिः महेन्द्रो धनदः कालो यमः सोमो अपाम्पतिः पितरो वसवः साध्या अश्विनौ मरुतो मनुः वायुर्वह्निः प्रजाप्राणो ऋतुकर्ता प्रभाकरः आदित्यः सविता सूर्यः खगः पूषा गभस्तिमान् सुवर्णसदृशो भानुर्हिरण्यरेता दिवाकरः हरिदस्वः सहस्रार्चिः सप्तसप्तिर्मरीचिमान् तिमिरोन्मथनः शम्भुस्त्वष्टा मार्तण्डकोऽंशुमान् हिरण्यगर्भः शिशिरस्तपनो भास्करो रविः अग्निगर्भोदितेः पुत्रः शङ्खः शिशिरनाशनः व्योमनाथस्तमो भेदी ऋग्जजुःषामपारगः घनवृष्टिरपां मित्रो विन्ध्यवीथिप्लवङ्गमः आतपीमण्डली मृत्युः पिङ्गलः सर्वतापनः कविर्विश्वो महातेजाः रक्तः सर्वभवोद्भवः नक्षत्रग्रहताराणाम् अधिपो विश्वभावनः तेजसामपि तेजस्वी द्वादशात्मन्नमोऽस्तु ते नमः पूर्वाय गिरये पश्चिमायाद्रये नमः ज्योतिर्गणानां पतये दिनाधिपतये नमः जयाय जयभद्राय हर्यस्वाय नमो नमः नमो नमः सहस्रांशो आदित्याय नमो नमः नम उग्राय वीराय सारंगाय नमो नमः नमः पद्मप्रबोधाय मार्ताण्डाय नमो नमः ब्रह्मेशानाच्युतेशाय सूर्यायादित्यवर्चसे भास्वते सर्वभक्ष्याय रौद्राय वपुषे नमः तमोघ्नाय हिमघ्नाय शत्रुघ्नायामितात्मने कृतघ्नघ्नाय देवाय ज्योतिषां पतये नमः तप्तचामीकराभाय वह्नये विश्वकर्मणे नमस्तमोभिनिघ्नाय रुचये लोकसाक्षिणे नाशयत्येष वैभूतं तदेव सृजति प्रभुः पायत्येष तपत्येष वर्षत्येष गभस्तिभिः एष सुप्तेषु जागर्ति भूतेषु परिनिष्ठितः एष एवाग्निहोत्रं च फलं चैवाग्निहोत्रिणां वेदाश्च कृतवश्चैव क्रतूनां फलमेव च यानि कृत्यानि लोकेषु सर्व एषु रविः प्रभुः एनमापत्सु कृच्छेषु कान्तारेषु भयेषु च कीर्तयन् पुरुषः कश्चिन् नावशीतति राघव पूजयस्वेनमेकाग्रो देवदेवं जगत्पतिम् एतत् त्रिगुणितं जप्त्वा युद्धेषु विजयस्यसि अस्मिन् क्षणे महाबाहो रावणं त्वं वधिष्यसि एवमुक्त्वा तदागस्त्यो जगाम च यथागतम् एतत् श्रुत्वा महातेजा नष्टशोको भवत्तदा धारयामास सुप्रीतो राघवः प्रियतात्मवान् आदित्यं प्रेक्ष्य जप्त्वा तु परमहर्षमवाप्तवान् त्रिराचम्य शुचिर्भूत्वा धनुरादाय वीर्यवान् रावणं प्रेक्ष्य हृष्टात्मा युद्धाय समुपस्थितं सर्वयत्नेन महता वधे तस्य धृतोऽभवत् अथ रविर्वदन्निरीक्ष्य रामं मुदितमनाः परमं प्रहस्यमाणः निशिचरपतिसंशयं विदित्वा
सुरगणमध्यगतो वचस्त्वरेति। ॐ श्री सूर्यनारायणाय नमः। अथ सूर्यस्तोत्रम् विनियोगः। अस्य श्री भगवदादित्यस्तोत्रमहामन्त्रस्य अगस्त्य भगवान् ऋषिः अनुष्टुप् छन्दः। श्री सूर्यनारायणो देवता। ह्रां बीजं ह्रीं शक्तिः ह्रूं कीलकं। श्री सूर्यनारायण देवता प्रसाद सिद्ध्यर्थे पाठे विनियोगः। अथ ध्यानम्। ध्याये सूर्यमनन्तशक्तिकिरणं तेजोमयं भास्वरं भक्तानामभयप्रदं दिनकरं ज्योतिर्मयं शङ्करम् आदित्यं जगदीशमच्युतमजं त्रैलोक्यचूडामणिं भक्ताभीष्टवरप्रदं दिनमणिं मार्तण्डमाद्यं शुभम्। अथ स्तोत्रम्। ब्रह्मा विष्णुश्च रुद्रश्च ईश्वरश्च सदाशिवः पञ्चब्रह्ममयाकाराः येन जाता नमामि तं। कालात्मा सर्वभूतात्मा वेदात्मा विश्वतोमुखः जन्म मृत्युजरा व्याधि संसारभयनाशनः ब्रह्मस्वरूप उदये मध्याह्ने तु सदाशिवः अस्तकाले स्वयं विष्णुः त्रयीमूर्तिदिवाकरः एकचक्रो रथो यस्य दिव्यः कनकभूषितः सोऽयं भवतु नः प्रीतः पद्महस्तो दिवाकरः। पद्महस्तः परञ्ज्योतिः परेशाय नमो नमः। अण्डयोने कर्मसाक्षिन् आदित्याय नमो नमः। कमलासनदेवेश कर्मसाक्षिन्नमो नमः। धर्ममूर्ते दयामूर्ते तत्त्वमूर्ते नमो नमः। सकलेशाय सूर्याय सर्वज्ञाय नमो नमः। क्षयापस्मारगुल्मादि व्याधिहन्त्रे नमो नमः। सर्वज्वरहरं चैव सर्वरोगनिवारणं स्तोत्रमेतत् शिवप्रोक्तं सर्वसिद्धकरं परं सर्वसम्पत्करं चैव सर्वाभीष्टप्रदायकं सर्वसम्पत्करं चैव सर्वभीष्टप्रदायकम्। ॐ श्री सूर्यनारायणाय नमः इति श्री सूर्यस्तोत्रम् श्री सूर्यार्पणमस्तु। अथ श्री आदित्यहृदयस्तोत्रम्। ॐ ततो युद्धपरिश्रान्तं समरे चिन्तया स्थितं रावणं चाग्रतो दृष्ट्वा युद्धाय समुपस्थितं दैवतैश्च समागम्य दृष्टुमभ्यागतो रणम् उपगम्याब्रवीद् राममगस्त्यो भगवान् ऋषिः राम राम महाबाहो शृणु गुह्यं सनातनं येन सर्वान् नरीन् वत्स समरे विजयिष्यसि आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनं जयावहं जपं नित्यम् अक्षयं परमं शिवं सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनं चिन्ताशोकप्रशमनम् आयुर्वर्धनमुत्तमम् रश्मिमन्तं समुद्यन्तं देवासुरनमस्कृतं पूजयस्व विवस्वन्तं भास्करं भुवनेश्वरं सर्वदेवात्मको येष तेजस्वी रश्मिभावनः एष देवासुरगणान् लोकान् पाति गभस्तिभिः एष ब्रह्मा च विष्णुश्च
शिवः स्कन्दः प्रजापतिः महेन्द्रो धनदः कालो यमः सोमो अपां पतिः पितरो वसवः साध्या अश्विनौ मरुतो मनुः वायुर्वह्निः प्रजाप्राण ऋतुकर्ता प्रभाकरः आदित्यः सविता सूर्यः खगः पूषा गभस्तिमान् सुवर्णसदृशो भानुर्हिरण्यरेता दिवाकरः हरिदस्वः सहस्रार्चिः सप्तसप्तिर्मरीचिमान् तिमिरोन्मथनः शम्भुस्त्वष्टा मार्तण्डकोऽंशुमान् हिरण्यगर्भः शिशिरस्तपनो भास्करो रविः अग्निगर्भोदितेः पुत्रः शङ्खः शिशिरनासनः व्योमनाथस्तमो भेदी ऋग्जजुःषामपारगः घनवृष्टिरपां मित्रो विन्ध्यवीथिप्लवङ्गमः आतपीमण्डली मृत्युः पिङ्गलः सर्वतापनः कविर्विश्वो महातेजाः रक्तः सर्वभवोद्भवः नक्षत्रग्रहताराणाम् अधिपो विश्वभावनः तेजसामपि तेजस्वी द्वादशात्मन्नमोऽस्तु ते नमः पूर्वाय गिरये पश्चिमायाद्रये नमः ज्योतिर्गणानां पतये दिनाधिपतये नमः जयाय जयभद्राय हर्यस्वाय नमो नमः नमो नमः सहस्रांशो आदित्याय नमो नमः नम उग्राय वीराय सारंगाय नमो नमः नमः पद्मप्रबोधाय मार्ताण्डाय नमो नमः ब्रह्मेशानाच्युतेशाय सूर्यायादित्यवर्चसे भास्वते सर्वभक्ष्याय रौद्राय वपुषे नमः तमोघ्नाय हिमघ्नाय शत्रुघ्नायामितात्मने कृतघ्नघ्नाय देवाय ज्योतिषां पतये नमः तप्तचामीकराभाय वह्नये विश्वकर्मणे नमस्तमोभिनिघ्नाय रुचये लोकसाक्षिणे नाशयत्येष वैभूतं तदेव सृजति प्रभुः पायत्येष तपत्येष वर्षत्येष गभस्तिभिः एष सुप्तेषु जागर्ति भूतेषु परिनिष्ठितः एष एवाग्निहोत्रं च फलं चैवाग्निहोत्रिणां वेदाश्च कृतवश्चैव क्रतूनां फलमेव च यानि कृत्यानि लोकेषु सर्व एषु रविः प्रभुः एनमापत्सु कृच्छेषु कान्तारेषु भयेषु च कीर्तयन् पुरुषः कश्चिन् नावशीतति राघव पूजयस्वेनमेकाग्रो देवदेवं जगत्पतिम् एतत् त्रिगुणितं जप्त्वा युद्धेषु विजयस्यसि अस्मिन् क्षणे महाबाहो रावणं त्वं वधिष्यसि एवमुक्त्वा तदागस्त्यो जगाम च यथागतम् एतत् श्रुत्वा महातेजा नष्टशोको भवत्तदा धारयामास सुप्रीतो राघवः प्रियतात्मवान् आदित्यं प्रेक्ष्य जप्त्वा तु परमहर्षमवाप्तवान् त्रिराचम्य शुचिर्भूत्वा धनुरादाय वीर्यवान् रावणं प्रेक्ष्य हृष्टात्मा युद्धाय समुपस्थितं सर्वयत्नेन महता वधे तस्य धृतोऽभवत् अथ रविर्वदन्निरीक्ष्य रामं मुदितमनाः परमं प्रहस्यमाणः निशिचरपतिसंशयं विदित्वा सुरगणमध्यगतो वचस्त्वरेति ॐ श्री सूर्यनारायणाय नमः। अथ सूर्यस्तोत्रम् विनियोगः। अस्य श्री भगवदादित्यस्तोत्रमहामन्त्रस्य अगस्त्य भगवान् ऋषिः अनुष्टुप् छन्दः। श्री सूर्यनारायणो देवता। ह्रां बीजं ह्रीं शक्तिः ह्रूं कीलकं श्री सूर्यनारायण देवता प्रसाद सिद्ध्यर्थे पाठे विनियोगः। अथ ध्यानम्।
ध्याये सूर्यमनन्तशक्तिकिरणं तेजोमयं भास्वरं भक्तानामभयप्रदं दिनकरं ज्योतिर्मयं शङ्करम् आदित्यं जगदीशमच्युतमजं त्रैलोक्यचूडामणिं भक्ताभीष्टवरप्रदं दिनमणिं मार्तण्डमाद्यं शुभम् अथ स्तोत्रम् ब्रह्मा विष्णुश्च रुद्रश्च ईश्वरश्च सदाशिवः पञ्चब्रह्ममयाकाराः येन जाता नमामि तं कालात्मा सर्वभूतात्मा वेदात्मा विश्वतोमुखः जन्ममृत्युजराव्याधि संसारभयनाशनः ब्रह्मस्वरूप उदये मध्याह्ने तु सदाशिवः अस्तकाले स्वयं विष्णुः त्रयीमूर्तिदिवाकरः एकचक्रो रथो यस्य दिव्यः कनकभूषितः सोऽयं भवतु नः प्रीतः पद्महस्तो दिवाकरः पद्महस्तः परञ्ज्योतिः परेशाय नमो नमः अण्डयोने कर्मसाक्षिन् आदित्याय नमो नमः कमलासनदेवेश कर्मसाक्षिन्नमो नमः धर्ममूर्ते दयामूर्ते तत्त्वमूर्ते नमो नमः सकलेशाय सूर्याय सर्वज्ञाय नमो नमः क्षयापस्मारगुल्मादि व्याधिहन्त्रे नमो नमः सर्वज्वरहरं चैव सर्वरोगनिवारणं स्तोत्रमेतच्छिवप्रोक्तं सर्वसिद्धकरं परं सर्वसम्पत्करं चैव सर्वाभीष्टप्रदायकं सर्वसम्पत्करं चैव सर्वभीष्टप्रदायकम् ॐ श्री सूर्यनारायणाय नमः इति श्री सूर्यस्तोत्रम् श्री सूर्यार्पणमस्तु। अथ श्री आदित्यहृदयस्तोत्रम् ॐ ततो युद्धपरिश्रान्तं समरे चिन्तया स्थितं रावणं चाग्रतो दृष्ट्वा युद्धाय समुपस्थितं दैवतैश्च समागम्य द्रष्टुमभ्यागतो रणम् उपगम्याब्रवीद्राम मगस्त्यो भगवान् ऋषिः राम राम महाबाहो शृणुगुह्यं सनातनं येन सर्वानरीन् वत्स समरे विजयस्यसि आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनं जयावहं जपं नित्यम् अक्षयं परमं शिवं सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनं चिन्ताशोकप्रशमनम् आयुर्वर्धनमुत्तमम् रश्मिमन्तं समुद्यन्तं देवासुरनमस्कृतं पूजयस्व विवस्वन्तं भास्करं भुवनेश्वरं सर्वदेवात्मको येष तेजस्वी रश्मिभावनः एष देवासुरगणान् लोकान् पाति गभस्तिभिः एष ब्रह्मा च विष्णुश्च शिवः स्कन्दः प्रजापतिः महेन्द्रो धनदः कालो यमः सोमो अपां पतिः पितरो वसवः साध्या अश्विनौ मरुतो मनुः वायुर्वह्निः प्रजाप्राणो ऋतुकर्ता प्रभाकरः आदित्यः सविता सूर्यः खगः पूषा गभस्तिमान् सुवर्णसदृशो भानुर्हिरण्यरेता दिवाकरः हरिदस्वः सहस्रार्चिः सप्तसप्तिर्मरीचिमान् तिमिरोन्मथनः शम्भुस्त्वष्टा मार्तण्डकोऽंशुमान् हिरण्यगर्भः शिशिरस्तपनो भास्करो रविः
अग्निगर्भोदितेः पुत्रः शङ्खः शिशिरनासनः व्योमनाथस्तमो भेदी ऋग्जजुःषामपारगः घनवृष्टिरपां मित्रो विन्ध्यवीथिप्लवङ्गमः आतपीमण्डली मृत्युः पिङ्गलः सर्वतापनः कविर्विश्वो महातेजाः रक्तः सर्वभवोद्भवः नक्षत्रग्रहताराणाम् अधिपो विश्वभावनः तेजसामपि तेजस्वी द्वादशात्मन्नमोऽस्तु ते नमः पूर्वाय गिरये पश्चिमायाद्रये नमः ज्योतिर्गणानां पतये दिनाधिपतये नमः जयाय जयभद्राय हर्यस्वाय नमो नमः नमो नमः सहस्रांशो आदित्याय नमो नमः नम उग्राय वीराय सारंगाय नमो नमः नमः पद्मप्रबोधाय मार्ताण्डाय नमो नमः ब्रह्मेशानाच्युतेशाय सूर्यायादित्यवर्चसे भास्वते सर्वभक्ष्याय रौद्राय वपुषे नमः तमोघ्नाय हिमघ्नाय शत्रुघ्नायामितात्मने कृतघ्नघ्नाय देवाय ज्योतिषां पतये नमः तप्तचामीकराभाय वह्नये विश्वकर्मणे नमस्तमोभिनिघ्नाय रुचये लोकसाक्षिणे नाशयत्येष वैभूतं तदेव सृजति प्रभुः पायत्येष तपत्येष वर्षत्येष गभस्तिभिः एष सुप्तेषु जागर्ति भूतेषु परिनिष्ठितः एष एवाग्निहोत्रं च फलं चैवाग्निहोत्रिणां वेदाश्च कृतवश्चैव क्रतूनां फलमेव च यानि कृत्यानि लोकेषु सर्व एषु रविः प्रभुः एनमापत्सु कृच्छ्रेषु कान्तारेषु भयेषु च कीर्तयन् पुरुषः कश्चिन् नावशीतति राघव पूजयस्वेनमेकाग्रो देवदेवं जगत्पतिम् एतत् त्रिगुणितं जप्त्वा युद्धेषु विजयस्यसि अस्मिन् क्षणे महाबाहो रावणं त्वं वधिष्यसि एवमुक्त्वा तदागस्त्यो जगाम च यथागतम् एतत् श्रुत्वा महातेजा नष्टशोको भवत्तदा धारयामास सुप्रीतो राघवः प्रियतात्मवान् आदित्यं प्रेक्ष्य जप्त्वा तु परमहर्षमवाप्तवान् त्रिराचम्य शुचिर्भूत्वा धनुरादाय वीर्यवान् रावणं प्रेक्ष्य हृष्टात्मा युद्धाय समुपस्थितं सर्वयत्नेन महता वधे तस्य धृतोऽभवत् अथ रविर्वदन्निरीक्ष्य रामं मुदितमनाः परमं प्रहस्यमाणः निशिचरपतिसंशयं विदित्वा सुरगणमध्यगतो वचस्त्वरेति ॐ श्री सूर्यनारायणाय नमः। अथ सूर्यस्तोत्रम् विनियोगः। अस्य श्री भगवदादित्यस्तोत्रमहामन्त्रस्य अगस्त्य भगवान् ऋषिः अनुष्टुप् छन्दः श्री सूर्यनारायणो देवता ह्रां बीजं ह्रीं शक्तिः ह्रूं कीलकं श्री सूर्यनारायण देवता प्रसाद सिद्ध्यर्थे पाठे विनियोगः। अथ ध्यानम् ध्याये सूर्यमनन्तशक्तिकिरणं तेजोमयं भास्वरं भक्तानामभयप्रदं दिनकरं ज्योतिर्मयं शङ्करम् आदित्यं जगदीशमच्युतमजं त्रैलोक्यचूडामणिं भक्ताभीष्टवरप्रदं दिनमणिं मार्तण्डमाद्यं शुभम्। अथ स्तोत्रम् ब्रह्मा विष्णुश्च रुद्रश्च ईश्वरश्च सदाशिवः पञ्चब्रह्ममयाकाराः येन जाता नमामि तम्
कालात्मा सर्वभूतात्मा वेदात्मा विश्वतोमुखः जन्ममृत्युजराव्याधि संसारभयनाशनः ब्रह्मस्वरूप उदये मध्याह्ने तु सदाशिवः अस्तकाले स्वयं विष्णुः त्रयीमूर्तिदिवाकरः एकचक्रो रथो यस्य दिव्यः कनकभूषितः सोऽयं भवतु नः प्रीतः पद्महस्तो दिवाकरः पद्महस्तः परञ्ज्योतिः परेशाय नमो नमः अण्डयोने कर्मसाक्षिन् आदित्याय नमो नमः कमलासनदेवेश कर्मसाक्षिन्नमो नमः धर्ममूर्ते दयामूर्ते तत्त्वमूर्ते नमो नमः सकलेशाय सूर्याय सर्वज्ञाय नमो नमः क्षयापस्मारगुल्मादि व्याधिहन्त्रे नमो नमः सर्वज्वरहरं चैव सर्वरोगनिवारणं स्तोत्रमेतच्छिवप्रोक्तं सर्वसिद्धकरं परं सर्वसम्पत्करं चैव सर्वाभीष्टप्रदायकं सर्वसम्पत्करं चैव सर्वभीष्टप्रदायकम् ॐ श्री सूर्यनारायणाय नमः इति श्री सूर्यस्तोत्रम् श्री सूर्यार्पणमस्तु। अथ श्री आदित्यहृदयस्तोत्रम् ॐ ततो युद्धपरिश्रान्तं समरे चिन्तया स्थितं रावणं चाग्रतो दृष्ट्वा युद्धाय समुपस्थितं दैवतैश्च समागम्य दृष्टुमभ्यागतो रणम् उपगम्याब्रवीद्राम मगस्त्यो भगवान् ऋषिः राम राम महाबाहो शृणु गुह्यं सनातनं येन सर्वानरीन् वत्स समरे विजयस्यसि आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनं जयावहं जपं नित्यम् अक्षयं परमं शिवं सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनं चिन्ताशोकप्रशमनम् आयुर्वर्धनमुत्तमम् रश्मिमन्तं समुद्यन्तं देवासुरनमस्कृतं पूजयस्व विवस्वन्तं भास्करं भुवनेश्वरं सर्वदेवात्मको येष तेजस्वी रश्मिभावनः एष देवासुरगणान् लोकान् पाति गभस्तिभिः एष ब्रह्मा च विष्णुश्च शिवः स्कन्दः प्रजापतिः महेन्द्रो धनदः कालो यमः सोमो अपां पतिः पितरो वसवः साध्या अश्विनौ मरुतो मनुः वायुर्वह्निः प्रजाप्राणो ऋतुकर्ता प्रभाकरः आदित्यः सविता सूर्यः खगः पूषा गभस्तिमान् सुवर्णसदृशो भानुर्हिरण्यरेता दिवाकरः हरिदस्वः सहस्रार्चिः सप्तसप्तिर्मरीचिमान् तिमिरोन्मथनः शम्भुस्त्वष्टा मार्तण्डकोऽंशुमान् हिरण्यगर्भः शिशिरस्तपनो भास्करो रविः अग्निगर्भोदितेः पुत्रः शङ्खः शिशिरनाशनः व्योमनाथस्तमो भेदी ऋग्जजुःषामपारगः घनवृष्टिरपां मित्रो विन्ध्यवीथिप्लवङ्गमः आतपीमण्डली मृत्युः पिङ्गलः सर्वतापनः कविर्विश्वो महातेजाः रक्तः सर्वभवोद्भवः नक्षत्रग्रहताराणाम् अधिपो विश्वभावनः तेजसामपि तेजस्वी द्वादशात्मन्नमोऽस्तु ते नमः पूर्वाय गिरये पश्चिमायाद्रये नमः
ज्योतिर्गणानां पतये दीनाधिपतये नमः। जयाय जयभद्राय हर्यस्वाय नमो नमः। नमो नमः सहस्रांशो आदित्याय नमो नमः। नम उग्राय वीराय सारंगाय नमो नमः। नमः पद्मप्रबोधाय मार्ताण्डाय नमो नमः। ब्रह्मेशानाच्युतेशाय सूर्यायादित्यवर्चसे भास्वते सर्वभक्ष्याय रौद्राय वपुषे नमः। तमोघ्नाय हिमघ्नाय शत्रुघ्नायामितात्मने कृतघ्नघ्नाय देवाय ज्योतिषां पतये नमः। तप्तचामीकराभाय वह्नये विश्वकर्मणे नमस्तमोभिनिघ्नाय रुचये लोकसाक्षिणे। नाशयत्येष वैभूतं तदेव सृजति प्रभुः पायत्येष तपत्येष वर्षत्येष गभस्तिभिः। एष सुप्तेषु जागर्ति भूतेषु परिनिष्ठितः। एष एवाग्निहोत्रं च फलं चैवाग्निहोत्रिणां वेदाश्च कृतवश्चैव क्रतूनां फलमेव च। यानि कृत्यानि लोकेषु सर्व एषु रविः प्रभुः। एनमापत्सु कृच्छ्रेषु कान्तारेषु भयेषु च कीर्तयन् पुरुषः कश्चिन् नावशीतति राघव। पूजयस्वेनमेकाग्रो देवदेवं जगत्पतिम् एतत् त्रिगुणितं जप्त्वा युद्धेषु विजयस्यसि। अस्मिन् क्षणे महाबाहो रावणं त्वं वधिष्यसि। एवमुक्त्वा तदागस्त्यो जगाम च यथागतम्। एतत् श्रुत्वा महातेजा नष्टशोको भवत्तदा धारयामास सुप्रीतो राघवः प्रियतात्मवान्। आदित्यं प्रेक्ष्य जप्त्वा तु परमहर्षमवाप्तवान्। त्रिराचम्य शुचिर्भूत्वा धनुरादाय वीर्यवान्। रावणं प्रेक्ष्य हृष्टात्मा युद्धाय समुपस्थितं सर्वयत्नेन महता वधे तस्य धृतोऽभवत्। अथ रविर्वदन्निरीक्ष्य रामं मुदितमनाः परमं प्रहस्यमाणः निशिचरपतिसंशयं विदित्वा सुरगणमध्यगतो वचस्त्वरेति। ॐ श्री सूर्यनारायणाय नमः। अथ सूर्यस्तोत्रम् विनियोगः। अस्य श्री भगवदादित्यस्तोत्रमहामन्त्रस्य अगस्त्य भगवान् ऋषिः अनुष्टुप् छन्दः। श्री सूर्यनारायणो देवता। ह्रां बीजं ह्रीं शक्तिः ह्रूं कीलकं। श्री सूर्यनारायण देवता प्रसाद सिद्ध्यर्थे पाठे विनियोगः। अथ ध्यानम्। ध्याये सूर्यमनन्तशक्तिकिरणं तेजोमयं भास्वरं भक्तानामभयप्रदं दिनकरं ज्योतिर्मयं शङ्करम्। आदित्यं जगदीशमच्युतमजं त्रैलोक्यचूडामणिं भक्ताभीष्टवरप्रदं दिनमणिं मार्तण्डमाद्यं शुभम्। अथ स्तोत्रम्। ब्रह्मा विष्णुश्च रुद्रश्च ईश्वरश्च सदाशिवः पञ्चब्रह्ममयाकाराः येन जाता नमामि तं। कालात्मा सर्वभूतात्मा वेदात्मा विश्वतोमुखः जन्ममृत्युजराव्याधि संसारभयनाशनः। ब्रह्मस्वरूप उदये मध्याह्ने तु सदाशिवः अस्तकाले स्वयं विष्णुः त्रयीमूर्तिदिवाकरः। एकचक्रो रथो यस्य दिव्यः कनकभूषितः सोऽयं भवतु नः प्रीतः पद्महस्तो दिवाकरः। पद्महस्तः परञ्ज्योतिः
परेशाय नमो नमः। अंडयोने कर्मसाक्षिन् आदित्याय नमो नमः। कमलासनदेवेश कर्मसाक्षिन्नमो नमः। धर्ममूर्ते दयामूर्ते तत्त्वमूर्ते नमो नमः। सकलेशाय सूर्याय सर्वज्ञाय नमो नमः। क्षयापस्मारगुल्मादि व्याधिहन्त्रे नमो नमः। सर्वज्वरहरं चैव सर्वरोगनिवारणं स्तोत्रमेतत् शिवप्रोक्तं सर्वसिद्धकरं परं। सर्वसम्पत्करं चैव सर्वाभीष्टप्रदायकं सर्वसम्पत्करं चैव सर्वभीष्टप्रदायकम्। ॐ श्री सूर्यनारायणाय नमः इति श्री सूर्यस्तोत्रम्। श्री सूर्यार्पणमस्तु।